अत्र तु सिद्धान्तस्य किं वैशिष्ट्यं मया चिन्तितम् इति कि अत्र जातकसंहितादीनां ज्ञाने अस्य ज्ञाने च ज्योतिषशास्त्रस्य विचारे दैवज्ञः शून्यो भवति। तो सिद्धान्तपरिभाषानुरूपं दिग्देशकालानां ज्ञानम् अनेनैव भवति इति अस्पृष्टत्वात् तदारभूतानां जातकसंहितादीनां दिग्देशकालज्ञाने अकिञ्चित् कारकत्वात् अवश्यमेव अध्येतव्यः सिद्धान्तस्कन्धः। ग्रह तिथिसारिण्यस्तदुपकरणभूतं यन्त्रादिकं च सर्वम् अत्रैवान्तर्भूतम्। अत्र संहिताहोरास्कन्धयोः पूर्णज्ञाने अपि ज्योतिषकार्यसम्पादने सिद्धान्तस्यान् अध्येतॄणां स्थितिषु भित्तौ निर्मितं राज्ञः चित्रमिवा सुघटितकाष्ठस्य कण्ठीरिव यो भवति। अत्र तु कि जानन जातकसंहिता सगणितस्कन्धैकदेशायपि ज्योतिषशास्त्रविशारसारचतुरः प्रश्नेष्वकिञ्चित्करः यः सिद्धान्तमनन्तयुक्तविततं नो वेति भीतौ यथा राजा चित्रमयोऽथवा सुघटितः काष्ठस्य कण्ठीरवः। अस्य उदाहरणे तत्रैव भास्करेण गर्जतहस्तिभिः रहितराज्यसैन्यैव आम्रवृक्षैः रहित उद्यानमिव योषितप्रोषितनूतनप्रियतमा इव सिद्धान्तज्ञानानभिज्ञः दैवज्ञः स्थितः प्रतिपाद्यता वर्धिते। किं तो गर्जतकुञ्जरवर्जिता नृपचमुरप्युर्जिता स्वादिकैरुद्यानं च्युतवृक्षमथवा पाथो विहीनं सरः योषितप्रोषितनूतनप्रियतमा यद्यन्नभात्युच्चकैः ज्योतिषशास्त्रमिदं तथैव विबुधां सिद्धान्तहीनं जगुः। तो सिद्धांत ज्ञानहीन दैवज्ञस्योपलंकारेण कृतेन भास्करवर्णेनास्य वैशिष्ट्यं स्वतः एव सिद्ध्यति। अत्र तु गोलाध्यायस्य प्रयोजनकथनावसरे आचार्यभास्करेण प्रतिपादितं यत्र ग्रहाणां मध्यमादारभ्य स्पष्टपर्यन्तं गणितस्योपपत्तिज्ञानं विना दैवज्ञं खगोलशास्त्रज्ञानां मध्ये तद्विषयकथत्वात् विवेचनायां समर्थः एव न धत्ते। समीचीनम्। अत्र किं नाम प्रत्यक्षं ज्योतिषं शास्त्रं। प्रत्यक्षं ज्योतिषं शास्त्रं किं तो वेदांगेषु ज्योतिषशास्त्रस्य स्थानं केवलं विशिष्टम् अपि तु अन्यशास्त्रापेक्षया आवश्यकं महत्वपूर्णं च वर्तते। यतो हि लोकहितभावनया ब्राह्मणा प्रवर्तितम् इदं वेदांगरूपेण ज्योतिषशास्त्रं कालविधानशास्त्रम् इति। वेदविहित समस्तमपि कार्यं कालाधीनं। वेदविहित समस्तमपि समस्तं कार्यं कालाधीनं। कर्मणः शास्त्रविहितानां कालानां निर्धारणेनैव अस्मादेव शास्त्रं सम्भवति, येन अस्य वैशिष्ट्यं सर्वतोभावेन सिद्ध्यति। वेदांगज्योतिषे आचार्यलगधेन ज्योतिषं मूर्धनि संस्थितम्। लगधेन मुनिना उक्तं कि ज्योतिषं मूर्धनि संस्थितं शिरोमणौ आचार्यभास्करेण च ज्योतिषाम् अंगेन हीनो नः किञ्चित्करः इति उक्त्वा स्थानस्य वेदांगेषु उच्चतरं निरूपितम्। चक्षुषा अंगेन हीनो न किञ्चित्करः इत्यस्मात् वेदांगेषु उच्चतरं निरूपितम् इति। अत्र तु प्रत्यक्षं ज्योतिषशास्त्रं मध्ये अन्यानि बहुविषयानि सन्ति। एवमेव कि संसाध्य अस्पष्टतरं बीजं नलिकादियन्त्रेभ्यः तत् संस्कृतग्रहेभ्यः कर्तव्यो निर्णयादेशौ। दामोदरपद्धतौ कि यान्ति संसाधितः खेटा येन दृग्गणितैक्यं तेन पक्षेण ते कार्याः स्फुटा तत्समयोद्भवाः। इतोपि
यथा भटः प्रौढरडोत्कटोऽपि शास्त्रैर्विमुक्तपरिभूतमेति तद्वन्महाज्योतिषनिस्तुषोऽपि यंत्रेण हीनो गडकस्तथैव। आदि आदि वर्णनम और एवं एवं प्रमुख रूपेण वर्णनम के अप्रत्यक्षाणि शास्त्राणि विवादस्तु विवादस्तेषु केवलम प्रत्यक्षम ज्योतिषम शास्त्रम चंद्रार्कौ यत्र साक्षिणौ। अधुना पुनरपि कालांतरजन्य प्रभावात् ग्रहगणित सिद्धांतेषु स्थूलता समागतो अस्ति। येन जनाः आक्षिपन्ति शास्त्रं मेनम् अत्र आवश्यकता अस्ति पुनश्च क्रमबद्धरीत्या अध्ययनं पूर्वकं प्रत्यक्षता सम्पादनस्येति। इति ज्योतिषशास्त्रस्य प्रत्यक्षं ज्योतिषं शास्त्रे विषयं मया प्रतिपादितं, मया स्पष्टं। समीचीनं। नमो नमः।